मोदन्ति प्रचोदयात्मा। ॐ गं गणपतये नमो गं गणपतये नमः ह्रीं गं गणपतये नमः ह्रीं गं गणपतये नमः ह्रीं गं गणपतये नमः। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दृष्टारिविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रं धरं देवं विघ्नविघ्नविनाशिनं। ओम हां ह्रीं हूं हुं हैं हं हं हेरम्बाय नमः। सर्वसिद्धिप्रदोषितं सिद्धिबुद्धिप्रदो भवति पितार्थप्रदशं हि सततं मोदकप्रियः सिन्दूरारुणनेत्रं च पूजितो वरदायक इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्तेऽहं च गेहं च स्वयं लक्ष्मी नमोऽस्तु। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रं धरं देवं विघ्नव्यूहविनाशिनम्। ॐ हां ह्रीं हूं हैं हं हं हेरम्बाय नमो नमः। सर्वसिद्धिप्रदो अश्रितं सिद्धिबुद्धिप्रदो भवति पितार्थप्रदस्त्वं हि सततं मोदकप्रियः सिन्दूरारुणनेत्रं च पूजितो वरदायक इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः